ओं श्री महागणाधिपतये नमः महासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्। ओं शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्नो देव्यभयन्नो अस्तु शिवा दिशः प्रदिश उद्दिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः शान्तिः शान्तिः। ओं नमो ब्रह्मणे नमोऽस्त्वग्नये नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे महते करोमि। ओं शान्तिः शान्तिः शान्तिः। चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वर्णस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्थस्थुषश्च सूर्यो देवी मुषसंरोचमानां मर्यो न योषामभ्येति पश्चात् यत्राणरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रं भद्रास्वा हरितः सूर्यस्य चित्रा एतग्वा अनुमाद्या सह नमस्यन्तो दिवा पृष्ठमस्त्वपरिद्या वा पृथिवीयन्ति सद्यः तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततं संजभार यदेदयुक्तहरितस्रस्थादाद्रात्रि वासस्तनुते सिमस्मै तन्मित्रस्य वर्णस्याभिजक्षे सूर्यो रूपं कृणुते द्योरुपस्थे अनन्तमन्यदृषदस्य पाजः कृष्णमन्यद्धरितः सम्भरन्ति अद्यादेवा उदितः सूर्यस्य निर्महसः पिपृता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः। ओं नमो नारायणाय। इन्द्रं मित्रं वरुणमग्निमा हुरधो दिव्यः ससुपर्णो गरुत्मानो एकं सद्विप्रा बहुधावतं यज्ञं यमं मा तरिष्वा नमाहुः कृष्णं नियानं हरयः सुपर्णा अपोवसाना दिवमुत्पतन्ति त आववृत्रन् सदना धृतस्यादिद्घृतेन पृथिवी व्युद्यते। ओं नमो नारायणाय। हंसः शुचिषद्वसुरन्तरिक्षसद्धोता वेदिच दतिधिर्दुरो न सतु नृषद्वरसद्रुतसद्व्यो मसदब्जा गोजा अर्तजा अद्रिजा अर्थम्। ओं नमो नारायणाय। यत्वा सूर्यस्वर्भानुस्तमसा विद्यदासुरः अक्षेत्रविद्यधा मुग्धो भुवनान्यदीधयुः। ओं नमो नारायणाय। यदद्य सूर्यब्रवो नागावुद्यन्मित्राय वरुणाय सत्यं वयं देवत्रादिते स्याम तव प्रयासो आर्यमन् गृहन्तः। ओं नमो नारायणाय। भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः